तवाधारे मूले सहसमयया लास्यपरया नवात्मानं मन्ये नवरसमहाताण्डवनटम् उभाभ्यामेताभ्यामुदय विधिमुद्दिश्य दयया सनाथाभ्यां जज्ञे जनकजननीमज्जगदितम् गतैर्माणिक्यत्वं गगनमणिभिः सान्द्रघटितं किरीटं ते हैमं हिमगिरिसुते कीर्तयति यः सनीडे यच्छायाच्छुरणशबलं चन्द्रसकलं धनुःशौनासीरं किमिति न निबध्नाति धिषणाम् धुनोतु ध्वान्तं नस्तुलितदलितेन्दीवरवनं घनस्निग्धश्लक्ष्णं चिकुरनिकुरुम्बन्तव शिवे यदीयं सौरभ्यं सहजमुपलब्धुं सुमनसो वसन्त्यस्मिन् मन्ये वलमथनवाटी विटपिनाम् तनोतु क्षेमं नस्तव वदन सौन्दर्यलहरी परिवाहस्रोतस्सरणिरिव सीमन्तसरणिः वहन्ती सिन्दूरं प्रबलकभरी भारतिमिरद्विषां बृन्दैर्बन्धीकृतमिव नवीनार्ककिरणम् अराळै स्वाभाव्यादलिकलभसश्रीभिरलकैः परीत्तन्ते वक्त्रं परिहसति पङ्केरुहरुचिं दरस्मेरे यस्मिन् दशनरुचिकिञ्चल्करुचिरे सुगन्धौ माद्यन्ति स्मरदहनचक्षुर्मधुलिहः